कल्याणी, अस्ति वा कल्याणी। महोदयास्मि। षष्ठाध्याये चतुर्थः पादः इणो यण। इणो यण, इणो यण। एरनेकाचो संयोगपूर्वस्य। एरनेकाचो संयोगपूर्वस्य। एरनेकाचो संयोगपूर्वस्य। ओ सुपि, ओ सुपि, ओ सुपि। वर्षाभ्वश्च। वर्षाभ्वश्च, वर्षाभ्वश्च। नभूसु धियोः। नभूसु धियोः, नभूसु धियोः। छन्दस्युभयथा। छन्दस्युभयथा, छन्दस्युभयथा। हुष्णुवो सार्वधातुके। हुष्णुवो सार्वधातुके, हुष्णुवो सार्वधातुके। भुवो वुग् लुङ् लिटोः। भुवो वुग् लुङ् लिटोः, भुवो वुग् लुङ् लिटोः। ऊदुपधाया गोहः। ऊदुपधाया गोहः, ऊदुपधाया गोहः। दोषोणौ। दोषोणौ, दोषोणौ। वा चित्तविरागे। वा चित्तविरागे, वा चित्तविरागे। मितां ह्रस्वः। मितां ह्रस्वः, मितां ह्रस्वः। छिन्नमूलो दीर्घोऽन्यतरस्याम्। चिन्नमुलोर्दीर्घोऽन्यतरस्यां। चिन्नमुलोर्दीर्घोऽन्यतरस्यां। खचि ह्रस्वः। खचि ह्रस्वः, खचि ह्रस्वः। ह्लादोनिष्ठायाम्। ह्लादोनिष्ठायां, ह्लादोनिष्ठायां। छादेर्घे द्युपसर्गस्य। छादेर्घे द्युपसर्गस्य। छादेर्घे द्युपसर्गस्य। इस्मन्त्रन्। इस्मन्त्रन् क्विषु च। इस्मन्त्रन् क्विषु च। इस्मन्त्रन् क्विषु च। गमहनजनखनघसां लोपः किङित्यनङि। गमहनजनखनघसां लोपः नित्यङि, नित्यनङि। गमहनजनखनघसां लोपः नित्यनङि। तनिपत्योश्छन्दसि। तनिपत्योश्छन्दसि, तनिपत्योश्छन्दसि। घसि भसोर्हलि च। घसि भसोर्हलि च, घसि भसोर्हलि च। हुजल्भ्यो हेऽर्धिः। हुजल्भ्योर्, हुजल्भ्यो हेऽर्धिः, हुजल्भ्यो हेऽर्धिः। श्रुश्रुणु प्रकृवृभ्यश्छन्दसि। श्रुश्रृण प्रकृवृभ्यश्छन्दसि। श्रुश्रृण प्रकृवृभ्यश्छन्दसि। अनितश्च। अनितश्च, अनितश्च। चिणोलुक्। चिणोलुक्, चिणोलुक्। अतो हेः। अतो हेः, अतो हेः। उतश्च प्रत्ययादसंयोगपूर्वात्। उतश्च प्रत्ययादसंयोगपूर्वात्। उतश्च प्रत्ययादसंयोगपूर्वात्। लोपश्चास्यान्यतरस्यां वोः।
लोपश्चास्यान्यतरस्याम्भोः नित्यं करोतेः नित्यं करोतेः ये च ये च अत उत सार्वधातुके अत उत सार्वधातुके अत उत सार्वधातुके श्नसोरल्लोपः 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 श्नाभ्यस्तयोरातः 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 ईहल्यघोः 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 इद्दरिद्रस्य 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 भियोऽन्यतरस्याम् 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 जहातेश्च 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 आचहौ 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 लोपो इ लोपो इ लोपो इ घ्वसोरेद्धावभ्यासलोपश्च घ्वसोरेद्घावभ्यासलोपश्च घ्वसोरेद्घावभ्यासलोपश्च अत एकहल् मध्येनादेशादेर्लिटि अत एकहल् मध्येनादेशादेर्लिटि अत एकहल् मध्येनादेशादेर्लिटि थलि च सेटि थलि च सेटि थलि च सेटि त्रिफलभजत्रपश्च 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 राधो हिंसा 40 समाप्तं धन्यवादः धन्यवादः अतीव उत्तमरीत्या उक्तवती धन्यवादः so we should so I would request Kalyani and Vaishnavi to switch on their videos for a minute if possible. Kalyani and Vaishnavi, is it possible to switch on the video? Kalyani okay so Vaishnavi also cannot switch on, no? They feel shy. No. So they have been as a panelist for so many classes. We should really thank them for continuing to come and recite very patiently. And they are reciting very patiently and they are doing a very good job as panelists. They can actually be the teachers for the next batch or this batch itself. Such is the ability they have, but still they are there. Even Sumati Bhagini is there. So all these three students, Sumati, Kalyani and Vaishnavi, they are studying Vyakarana full time. So we should be very thankful for them that they are there in this class and they are chanting as panelists. So on behalf of all of you, I think I'm thanking them. See, many times we forget, we take for granted some of the things which people do. We think that, okay, anyhow they are doing. We forget to thank people many times, but they are doing their job. So and they have been doing for so many classes. Sometimes we fail to appreciate their sincerity with which they attend this class and all these things.